ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். இன்று ஆடி செவ்வாய். இன்று ராகு காலத்தில் துர்க்கைக்கு விளக்கேற்றி ஸ்ரீ துர்க்கை அன்னையின் இந்த ஸ்லோகங்களை சொல்வதால் ஆயுள், ஆரோக்கியம், ஐஸ்வர்யம், தன தானிய சம்ருத்தி, சந்தான பாக்கியம், ஞானம் முதலியன உண்டாகும். தடைப்படும் மங்கள செயல்கள் விரைவில் நடந்திட வழிவகுக்கும். எப்பேற்பட்ட ஆபத்திலிருந்தும் இது நம்மை ரட்சையாக காக்கும். இதை சொல்வதால் துஷ்ட சக்திகள் பயம் விலகும், தீராத கடும் வியாதிகளும் நீங்கி ஆரோக்கியம் மேம்படும். நாம் இந்த நன்னாளில் 3 அதிசக்தி வாய்ந்த துர்க்கையம்மனின் ஸ்லோகங்கள் ஸ்ரீ துர்கா சப்தஸ்லோகி, ஸ்ரீ குப்ஜிகா தந்திரத்தில் உள்ள ஸ்ரீ துர்கா தேவி கவச்சம், ஸ்ரீ சித்தேஸ்வரி தந்திரத்தில் உள்ள சிவபெருமானுக்கும் உமைக்கும் நடந்த சம்வாதமாக உள்ள ஸ்ரீ துர்கா ஆபதுதாராஷ்டகம் பாராயணம் செய்யலாம். இதை தினமுமே சொல்லலாம் அல்லது செவ்வாய், வெள்ளி, ஞாயிறு பண்டிகை தினங்கள் மற்றும் ராகு காலங்களில் துர்க்கையை பிரார்த்தித்து சொல்ல எண்ணிய காரியம் விரைவில் கைகூடும். ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ துர்கா சப்தஸ்லோகி. அத சப்தஸ்லோகி துர்கா சிவ உவாச்ச தேவி த்வம் பக்த சுலபே சர்வ காரிய விதாயினி கலௌஹி காரிய சித்தியர்த்தம் உபாயம் ப்ரூஹி யத்னதः. தேவி உவாச்ச ஸ்ருணு தேவ பிரவக்ஷ்யாமி கலௌ சர்வேஷ்ட சாதனம் மயா தவைவ ஸ்நேகேனாப்யம்பா ஸ்துதிः பிரகாஷ்யதே. ஓம் அஸ்ய ஸ்ரீ துர்கா சப்தஸ்லோகி ஸ்தோத்ர மகாமந்திரஸ்ய நாராயண ரிஷிஹ அனுஷ்டுபாதீனி சந்தாம்சி ஸ்ரீ மகாகாளி மகாலக்ஷ்மி மகாசரஸ்வத்யோ தேவதாः. ஸ்ரீ துர்கா பிரீத்யர்த்தம் சப்தஸ்லோகி துர்கா பாட்டே விநியோகः. ஞானினாமபி சேதாம்சி தேவி பகவதி he சா பலாதாக்ருஷ்ய மோகாய மகாமாயா பிரயச்சதி. दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि. दारिद्र्यदुःखभयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते. शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते. सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते. रोगानशेषानपहंसि तुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति. सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्. इति श्री दुर्गा सप्तश्लोकी सम्पूर्णा. श्री गुरुभ्यो नमः. ஸ்ரீ துர்காதேவி கவச்சம். ஸ்ரீ கணேஷாய நமः. ஈஸ்வர உவாச்ச शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं पठित्वा पाठयित्वा च नरो मुच्येत सङ्कटात्. अज्ञात्वा कवचं देवि दुर्गा मन्त्रं च यो जपेत् सनाप्नोति फलं तस्य परञ्च नरकं व्रजेत्. इदं गुह्यतमं देवि कवचं तव कथ्यते गोपनीयं प्रयत्नेन सावधानवधारय. उमादेवी शिरः पातु ललाटे शूलधारिणी चक्षुषी केचरी पातु कर्णौ चत्वरवासिनी सुगन्धा नासिके पातु वदनं सर्वधारिणी जिह्वां च चण्डिका देवी ग्रीवां सौभद्रिका तथा अशोकवासिनी चेतो द्वौ बाहू वज्रधारिणी कण्ठं पातु महावाणी जगन्माता स्तनद्वयं हृदयं ललिता देवी उदरं सिंहवाहिनी कटिं भगवती देवी द्वावूरु विन्ध्यवासिनी महाबला च जङ्घे द्वे पादौ भूतलवासिनी. एवं स्थितासि देवि त्वं त्रैलोक्ये रक्षणात्मिका रक्ष मां सर्वगात्रेषु दुर्गे देवि नमोऽस्तु ते. इत्येतत् कवचं देवि महाविद्या फलप्रद यः पठेत् प्रातरुत्थाय स हि तीर्थफलं लभेत्. योऽन्यसेत् कवचं देहे तस्य विघ्नं न क्वचित्. भूतप्रेतपिशाचेभ्यो भयं तस्य न विद्यते। इति श्रीकुब्जिकातन्त्रे श्रीदुर्गाकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। श्री दुर्गा आपदुद्धाराष्टकम् अथवा दुर्गा आपदुद्धार स्तोत्रम्। दुर्गा आपदुद्धार स्तवराजः। नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगत्तारिणि त्राहि दुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगि विज्ञानरूपे नमस्ते नमस्ते सदानन्द रूपे नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवि निस्तारकर्त्री नमस्ते जगत्तारिणि त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये जले सङ्कटे राजगेहे प्रवाते त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे। अपारे महादुस्तरेऽत्यन्तघोरे विपत्सागरे मज्जतां देहबाजां त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे। नमः चण्डिके चण्डदोर्दण्डलीला समुत्कण्डिता कण्डलाशेषशत्रोः त्वमेका गतिर्विघ्नसन्दोहहर्त्रि नमस्ते जगत्तारिणि त्राहि दुर्गे। त्वमेका सदाराधिता सत्यवादिन्यनेका किला क्रोधना क्रोधनिष्ठा इडा पिङ्गळा त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवि दुर्गे शिवे भीमनादे सदा सर्वसिद्धिप्रदातृस्वरूपे विभूतिः सतां कालरात्रिस्वरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे। शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिस्त्रासितानां नृपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवि दुर्गे प्रसीद। इदं स्तोत्रं मया प्रोक्तमापदुद्धारहेतुकम् त्रिसन्ध्यमेकसन्ध्यं वा पठनादोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले। सर्वं वा श्लोकमेकं वा यः पठेद् भक्तिमान् सदा स सर्वदुष्कृतं त्यक्त्वा प्राप्नोति परमं पदम्। पठनादस्य देवेशि किं न सिद्ध्यति भूतले। स्तवराजमिदं देवि संक्षेपात् कथितं मया। इति श्रीसिद्धेश्वरी तन्त्रे उमामहेश्वरसंवादे श्रीदुर्गापदुद्धारस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।